श्री श्रीरामभुजङ्गप्रयातस्तोत्रम् विशुद्धं परं सच्चिदानन्दरूपं गुणाधारमाधारहीनं वरेण्यं महांतं विभांतं गुहांतं गुणांतं सुखांतं स्वयं धाम रामं प्रपद्ये शिवं नित्यमेकं विभुं तारकाख्यं सुखाकारमाकारशून्यं सुमान्यं महेशं कलेशं सुरेशं परेशं नरेशं निरीशं महीशं प्रपद्ये यदावर्णयत्कर्णमूलेऽन्तकाले शिवो राम रामेति रामेति काश्यं तदेकं परं तारक ब्रह्मरूपं भजेहं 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 भजेहम् महारत्नपीठे शुभे कल्पमूले सुखासीममादित्यकोटिप्रकाशं सदा जानकी पेतमेकम् सदा रामचन्द्रं भजेऽहं भजेऽहम् क्वणद्रत्नमञ्जीरपादारविन्दं लसन्मेखलाचारुपीताम्बराढ्यं महारत्नहारोल्लसत्कौस्तुभाङ्गं नद चञ्चरीमञ्जरीलोलमालम् लसच्चन्द्रिकास्मेरशोणाधराभं समुद्यत्पतङ्गेन्दुकोटिप्रकाशं नमद्ब्रह्मरुद्रादिकोटिरत्ना स्फुरत्कान्तिनीराजनाराधिताङ्घ्रिम् पुरः प्राञ्जलिन् आञ्जनेयादिभक्तान् स्वचिन्मुद्रया भद्रया बोधयन्तं भजेहं भजेहं सदा रामचन्द्रं त्वदन्यं न यदा मत्समीपं कृतान्तः समेत्या प्रचण्डप्रकोपैर्भटैर्भीषयेन्मां तदा विष्करोषि त्वदीयं स्वरूपं सदा पत्प्रणाशं सकोदण्डबाणम् निजे मानसे मन्दिरे सन्निधेहि प्रसीद प्रसीद प्रभो रामचन्द्र ससौ मित्रिणा ससौमित्रिणा कैकयीनन्दनेन कै स्वशक्त्यानुभक्त्या च संसेव्यमाना स्वभक्ताग्रगण्यैकपीशैर्महेशैरनीकैरनेकैश्च राम प्रसीद नमस्ते नमोऽस्त्वीश राम प्रसीदा प्रशाधि प्रशाधि प्रकाशं प्रभो माम् दैवं परं मे यदेकं सुच मे न मन्ये यतो भूदमेयं वियाद्वायुतेजो जलोर्व्याधिकार्यं चरं चाचरं च चा। नमः सच्चिदानन्दरूपाय तस्मै नमो देवदेवाय रामाय तुभ्यं नमो जानकीजीवितेशाय तुभ्यं नमः पुण्डरीकायताक्षाय तुभ्यम् नमो भक्तियुक्तानुरक्ताय तुभ्यम् नमः पुण्यपुञ्जैकलभ्याय तुभ्यं नमो वेदवेद्याय चाद्याय पुंसे नमः नमो विश्वकर्त्रे नमो विश्वहर्त्रे नमो विश्वभोक्त्रे नमो विश्वमात्रे नमो विश्वनेत्रे नमो विश्वजेत्रे नमो विश्वपित्रे नमो विश्वमात्रे नमस्ते नमस्ते प्रभोग, प्रयोग, समस्तप्रपञ्च प्रभोगप्रयोगप्रमाणप्रवीण मदीयं मनस्तत्त्वदन्द्वन्द्वसेवां विधातुं प्रवृत्तं सुचैतन्यसिद्धै शिलापि त्वदङ्घ्रि क्षमासङ्गिरेणु प्रसादाद्दिचैतन्यमाधत्तरामा नरस्त्वदद्वन्द्वसेवाविधानात्सु चैतन्यमेतेति किं चित्रमत्र पवित्रं चरित्रं विचित्रं त्वदीयम् नराये स्मरत्यन्नहं रामचन्द्र भवन्तं भवान्तं भरन्तं भजन्तो लभन्ते कृतान्तं न पश्च्यन्त्यतोन्ते स पुण्यः स गण्यः शरण्यो ममायं नरो वेद यो देवचूडामणिं त्वाम् सदाकारमेकं चिदानन्दरूपं मनोवागगम्यं परं धाम राम प्रचण्डप्रतापप्रभावाभिभूता प्रभूतारिवीरप्रभो रामचन्द्र बलन्ते कथं वर्ण तेऽतीव बाल्ये यथोखण्डिचण्डीशकोदण्डदण्डम् दशग्रीव उग्रं सुपुत्रं स्वमित्रं सरिद्दुर्गमध्यस्थरक्षोगणेशं भवन्तं विना रामवीरो नरो वा सुरो वामरो वा जयत्कस्त्रिलोक्याम् सदा राम रामेति रामामृतं ते सदा राम आनन्दनिष्यन्दकन्दं पिबन्तं नमन्तं सुदन्तं हसन्तं हनूमन्तमन्तर्भजेतं निदान्तम् सदा राम रामेति रामामृतं ते सदा राम आनन्दनिष्यन्दकन्दं पिबन्तं नन्महं नैव मृत्योर्बिभेमि प्रसादादसादात्तवैव असीतासमेतैर्कोदण्डभूषैरसौमित्रिवन्द्यैरचण्डप्रतापैरलङ्केशकालैर्सुग्रीवमित्रैररामाभिधेयैरलं दैवतैर्न अवीरासनस्तैरचिन्मुद्रिकाढ्यै रभक्ताञ्जनेयादितत्त्वःप्रकाशै अमन्दारमूलैरमन्दारमालै ररामाभिदेयैरलं देवतैर्न असिन्धुप्रकोपैरवन्द्यप्रतापैरबन्धुप्रयाणैरमन्दस्मिताढ्यै अदण्डप्रवासैरखण्डप्रबोधैररामाभिधेयैरलं दैवतैर्नः हरे रामसीतापते रावणारे खरारे मुरारे सुरारे परेति लपन्तं नयन्तं सदा कालमेवं समालोकयालोकयाशेषबन्धो नमस्ते सुमित्रा सुपुत्राभिवन्द्या नमस्ते सदा कैकयिनन्दनेढ्या नमस्ते सदा वनाराधीशवन्द्या नमस्ते नमस्ते सदा रामचन्द्रीद प्रचण्डप्रतापा प्रसीद प्रसीद प्रचण्डारिकाला नुकम्पिन् प्रसीद प्रसीद प्रभो रामचन्द्र भुजङ्गप्रयातं परं वेदसारं मुदा रामचन्द्रस्य भक्त्या च नित्यं पठन् सन्ततं चिन्तयान्वात्तरङ्गे स एव स्वयं रामचन्द्रः स धन्यः इति श्रीशङ्कराचार्यविरचिता श्रीरामभुजङ्गप्रयातस्तोत्रं सम्पूर्णम् धन्यवादलु